वरुणाय गातुं यज्ञपदये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं तन्नो अस्मद्विपदे चिन्दुष्पदे ॐ शान्तिः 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 जातवेदसे सुनवामसो ममलाबीजतो इदः निवेदः तनः परुषजति दुर्गाणि विश्वानावे वसन्तुं दुरितात्यग्निः तामग्निवर्णां तमसाग्रहन्ति वैनोदनिः कर्म क्लेशविष्टाः दुर्गां देवीं शरणमहं प्रपद्ये अग्निर्मेणस्य तां स्वानुमे आदित्यवग्ने तपसोऽधिघातो वनस्पतिस्तव वृक्षोदबिल्वः तस्य फलान्तपथानुगन्तु मायान्तरायाश्च भाक्षा अलक्ष्मीः उपैतु मां देवसखकीर्तिश्चमनिनाथः साविर्भूतोऽस्पुरास्ते सङ्केत्यमुद्रिं ददातु मे पुष्टिपाशामलाञ्जेष्टा लक्ष्मीर्नाथयाम्यहम् अभूतिमसमुद्धिञ्च सर्वाग्निन्नुतमे गृहात् गन्धद्वारान्दुरारविषाम् नित्यपुष्टान्तरेषिणीम् ईश्वरीगुं सर्वभूतानां तामिकोपक्वये स्त्रियं श्रीर्मे भजतु लक्ष्मीर्मे नश्यतु मनसः काममापूतिं वाचस्तस्यमशीमहि यथोनां रूपमन्नस्य वजिश्रीशयतां दिशः अत्तमेन प्रजाभूतां येकं भवतर्गमा इयं वासे मे कुले मातरं पद्ममालिने तापसृजन्तु सिद्धान् ये तव समे गृहे देवीं मातरं श्रियं वासे मे कुले आर्द्रां पुष्करणे सुवर्णां हेममालिने सूर्यां ब्रह्मणीं लक्ष्मीं जातवेदो ममावः आर्द्रां यःकरणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां ब्रह्मणीं लक्ष्मीं जातवेदो ममावः ताम आवह जातवेदो लक्ष्मीमनपदामिनीं यस्यां रञ्जं प्रभूतङ्गावो दास्योश्वानो विन्देयं पुरुषानहं महादेव्यै च विद्महे विष्णु पत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् जातवेदसे सुनवामसोमराति झटो इदः तिवेदः सनः परुषतति दुर्गाणि विश्वा नावे वसन्तुं दुरितात्यग्निः तामग्निवर्णां तपसा गृह्णन्ति भैरोचनिं कर्म फलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसितरसे नमः अग्नेः त्वं पारयानव्यो अस्मान् स्वस्ति भरति दुर्गाणि विश्वा पूष्यं पृथिवी बहुला न भुर्वे भवातोकाय तनया यशंयोः विश्वानि नो दुर्गः जातवेदस्मिन् दुर्ननावा दुरितादिवर्षे अग्नेः त्रिवन्मनसा ज्ञानोऽस्माकं बोध्यभिदा तनूनाम् उतनाजितं सहमानमुग्रमग्निगुं कुवेमपरमासतस्तात् सनः परुषतति दुर्गाणि विश्वः क्षामद्देवो अतिदुरितात्यग्निः पत्नोऽसि कमेड्य द्वारेषु सनाश्च होता नव्यसतस्ते स्वाञ्चा आग्ने तनुवं पिप्रयस्वास्मभ्यञ्च सौभगमायजस्व भोभेज्जुष्टमयुधो निषित्तं तवेन्द्रविष्णो यनुसञ्चरेम नागस्य पुष्पमभिसंवसानो वैष्णवें लोक इहमादयन्ता तात्यायनाय विद्महे कन्या कुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् भूम्नाद्योर्वहिनान्तरिक्षं महित्वा उपस्थे ते देव्यदिदेग्निमन्नादमन्ना यायादधे आयिन्वो पुष्णिरक्रमे दशनन्मातरं पुनः पितरं च प्रिंसवः त्रिपुंशद्दामविराजति वाक्पदङ्गाय स्त्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्तश्चरतिरोचना वेक्षन्मयसस्वः मञ्जुनायदवत्या सुकल्पमध्ने तत्तव पुनस्त्वपयामसि सत्ये मञ्जुपरोक्यस्य पृथिवी मरुदद्वसे आदित्या विश्वे तद्देवा पतवश्च समावरन्नु मेदिनी देवी वसुन्धरा स्याद्वसुधा देवी वासुकी ब्रह्मवर्चसपुतुना स्तोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसूवरी सदने सत्यायिने सीता समुद्रवती सावित्री आनो देवी मुक्षिङ्गे महोदरणे महोद्यतिष्ठतु इन्द्रे सन्ने यज्ञे यज्ञे विभीषणे इन्द्रपत्नी व्यापिने सरसिजयः वायुमती जलसेने सैन्धाराजा सत्यं वो परिमेदने स्वपरिदत्तङ्गाय विष्णुपत्नी महीं देवी माधवी माधवप्रियां लक्ष्मीं प्रेसकीं देवी नमाम्यस्तुतवल्लभां
शङ्कराय विद्महे सर्वसिद्ध्यै च धीमहि तन्नो ददातु नमन्ति स्वानामृतस्य गोपां संज्ञामस्यापसृणोऽभिवादम् महीं देवीं विष्णुपत्नीमधूर्यां पते मे नागुम् अभिषादिधामः यथा विष्णुमुखायोक्तक्रमे महीं दिवं पृथिवीमन्तरिक्षं तत्रोणे तिस्रवैक्षमानाः यद्विश्वोकं विजामानाय बृंहते सोनाकुमारक्षरानिवेशने यच्चानश्चर्मसप्रधाः ऐतिर्देवागन्धर्वामनुष्याः चतुर्वसरास्तेषा गुंधर्वा भूतानां माता मेदिनी माता मही सावित्री गायत्री जगत्सर्वे पृथिवी बहुला पुष्पा भूता कथमाकाया सत्येत्यमुते जगतिष्ठः इक्षुषादेवस्य पराज्यैः आन्द्राशोभितमूले रत्नमणिमण्डपमध्ये चिन्तये सकललोकधरित्रेयं सामां विचित्रां नवरत्नभूषितां चतुर्भुजां तुङ्गभुजोधरान्वितां इन्दीवराक्षीं नवसारिमञ्जरीं सुगन्धराणां शरणं भजामहे तत्त्वनिबद्धौ न भवन्तु यत्र धीरा मनसा वाचमग्रदा तत्रा सखाय सख्यानि जालते भद्रेषां लक्ष्मीर्निहितादिवाचे तन्नो देवी सरस्वती वाचे वाजनीवति श्रीरामविप्रियवतु यत्कन्दसां प्रभो विश्वरूपः तन्तोभ्यो जमुदास्तं बभूव तमेन्द्रो मेधया स्तुनोतु अमुदस्य देवदारुणो भूयासं शरीरं देवदर्शनं विद्वाभे मधुमत्तमा पत्नाभ्यां भूरिविस्तरवं ब्रह्मणकोशोऽसि मेधया पीतः सुतं मे गोपाय आवहन्ते वितन्वाना कुर्वाणाचीरमात्मनः वासागं मगावश्च अन्नपाने च सर्वदा ततो मे श्रियमावः ब्रह्मशा पृथिवीस्सहस्राः आमायन्तु ब्रह्मचारिन् स्वाहा इमायन्तु ब्रह्मचारिन् स्वाहा समायन्तु ब्रह्मचारिन् स्वाहा समायन्तु ब्रह्मचारिन् स्वाहा यशोजनेशानि स्वाहा तेजानुवस्तसोसानि स्वाहा प्रविशानि स्वाहा समाभगप्रविश स्वाहा तस्मन् सहस्रशाके दिवगाहं त्रिभुजे स्वाहा यदा प्रवकायन्ति यथा मासः जलम् एवं मां ब्रह्मचारिणः दातरायन्तु सर्वतः स्वाहा देवेशोऽसि प्रमापद्य स्वाहा नमः पार्वतीपते हर हर महादेव हर महादेव भगवान् की चन्द्रशेखर भगवान् की अरुणाचलेश्वर भगवान् की भारत माता की श्री कृष्ण भगवान् की जगन्नाथ भगवान् की